अथ ब्रह्मणस्पतिसूक्तम्। ब्रह्मणस्पते त्वमस्य यन्ता सूक्तस्य बोधितनयं जजिह्वा विश्वत्तद्भद्रं यद्वन्ति देवाः बृहद्वदेम विदथे सुविराः स इमं सत्येभिः सखिभिः सुजद्भिः गोधाय संविदनः सैरत्र दत् ब्रह्मणस्पतिर्वृषभिर्वराहैः घर्मस्वेदेभिर्द्रविणं व्यानत ब्रह्मणस्पतेरभवत् यथावशम् सद्यो मन्युर्महि कर्मा करिष्यथाः योगा उदाजत्सा दिवे विचाभजत महीवरितिशवसा सरत्पृथक् इन्धानो अग्निं वनवद्वनुष्यताः कृतब्रह्माशु सुभद्रातः व्यहिता जातेन जातमतिश्रिप्रसहुंसते यय्युजं कृणुते ब्रह्मणस्पतिः ब्रह्मणस्पते सुयमस्य विश्वाः रायस्यामरथ्यो विवस्वताः वीरेषु वीराघुम् उपगृह्धिनं स्वम् यदीशानो ब्रह्मणा वेशिमीहवम् स ईजनेना सविसा सजन्मना सपुत्रैर्वजं भरते धनान्रिभिः देवानं यः पितरमाविवासति श्रद्धामना हविषा ब्रह्मणस्पतिम्। शिवसंकल्प सूक्तम्। यज्जाग्रतो दूरमुदैति दैवं तदु सूक्तस्य तथैवैति दूरं गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः सत्पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तर्मृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत परिगृहीतममृतेन सर्वम् येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामयजुंषि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिश्चित्तं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु
सुसारथिरश्वा आनिवयन्मनुष्यान्ने नियतेभिषुभिर्वाजिन इव हृत्प्रतिष्ठं यज्जिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु तन्मे मनः शिवसङ्कल्पमस्तु। ॐ तच्छं योरावृणीमहे अथ पुरुषसूक्तम्। ॐ तच्छं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठत् दशाङ्गुलम्। पुरुष एवेद्गुं सर्वं यद्भुतं यच्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुंश्च पुरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयपुरुषः पादोऽस्येहा भवात् पुनः। ततो विश्वं व्यक्रामत् शासनानशनेऽभि तस्माद् विराड जायत विराजो अधिपुरुषः। स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत। वसन्तो अस्यासिदाजम् ग्रीष्म इद्मः शरद्धवीः सप्तास्यासन् परिधयः त्रिसप्तः समिधः कृताः। देवा यद्यज्ञं तन्वाना अबध्नन् पुरुषं पशुं तं यज्ञं बहिर्षि प्रोक्षन् पुरुषं जातमग्रतः। तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतं पृषदाज्यम्। पशुपुंस्ताभुंश्चक्रे वायव्यान् अरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मात् जायत। तस्मादश्वा अजायन्त ये केचोभयादतः गावोह जज्ञिरे तस्मात् जाता अजावयः। यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु कावुरुपादाभुच्यते। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः उरु तदस्य यद्वैश्यः पब्ध्यागुं शूद्रो अजायत। चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत। मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽधं समवर्तत। पब्ध्यां भूमिर्दिशः श्रोत्रात् तथा लोकाहुम् अकल्पयन्। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे। सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते। धाता पुरस्ताद्य मुदा जहार शक्रप्रविद्वान् प्रदिशश्च तस्रः। तमेवं विद्वान् मृत इह भवति
नान्यः पन्था अयनाय विद्यते। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्। तेह नाकं महिमानः सचन्ते यत्र पूर्वे साधा सन्ति देवाः। अभ्यः सम्भुतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताधि। तस्य त्वष्टा विदधद्रुपमेति तत्पुरुषस्य विश्वमाजानमग्रे। वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात्। तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय। प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते। तस्य धीराः परिजानन्ति योनिम् मरीचिनां पदमिच्छन्ति वेधसः। यो देवेभ्य आतपति यो देवानां पुरोहितः। पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये। रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन्। यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे। ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे। नक्षत्राणि रूपम् अश्विनौ व्यातम् इष्टं मनिषान् अमुं मनिषान् सर्वं मनिषान्। ॐ शान्ति शान्ति शान्तिः। सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै। तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम्। विश्वन्नारायणं देवम् अक्षरं परमं पदम्। विश्वतः परमानित्यं विश्वन्नारायणं गुंहरिम्। विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति। पतिं विश्वस्यात्मेश्वरघुं शाश्वतघुं शिवमच्युतम्। नारायणं महाज्ञेयं विश्वात्मानं परायणम्। नारायणपरो ज्योतिरात्मा नारायणः परः। नारायणपरं ब्रह्मतत्त्वं नारायणः परः। नारायणपरो ध्याता ध्यानं नारायणः परः। यच्च किञ्चित् जगत्सर्वं दृश्यते हे श्रूयतेऽपि वा। अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः। अनन्तमव्ययगुं कविगुं समुद्रेन्तं विश्वशम्भुवम्। पद्मकोशप्रतिकाशगुं हृदयश्चाप्यधोमुखम्। अधोनिष्ट्यावितस्त्यान्ते नाभ्यामुपरि तिष्ठति। ज्वालमालाकुलं भाति विश्वस्यायतनं महत। सन्ततघुं शिलाभिस्तूलम्बत्याकोशसन्निभम्। तस्यान्ते सुशिरघुं सूक्ष्म तस्मिन् सर्वं प्रतिष्ठितम्। तस्य मध्ये महानग्निर्विश्वार्ची विश्वतोमुखः। सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः। तीर्यगूर्ध्वं मधश्चायी रश्मयस्तस्य सन्तता। सन्तापयति स्वं देहमापादतलं मस्तकाः। तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः। निलतो यदमध्यस्थाद्विद्युल्लेखेव भास्वरा।
निवारशुकवत्तन्वी पीता भास्वत्यनुपमा। तस्याः शिखायां मध्ये परमात्मा व्यवस्थितः। स ब्रह्मः स शिवः स हरिसेन्द्रः सोऽक्षरः परमस्वराटे। ऋतघं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम्। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। अथ दुर्गा सूक्तम्। ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः। तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम्। दुर्गां देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा। पुश्च पृथ्वी बहुला न उर्विभवातोकायतनयाय संयोः। विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरितातिपर्षि। अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम्। पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सधस्थात्। स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः। प्रत्नोषिकमिड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि। स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व। गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णोरनुसञ्चरेम। नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ताम्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। श्री सुक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं। यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां। कासोस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं। श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये। लक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तु मायान्तराय
छायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे शुत्वपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रेयतां यशः कर्दमे प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु सिद्धानि चिक्लितवस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिपिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मी जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दासोऽश्वान् विन्देयं पुरुषानहम् यशुचिः प्रयतो भूत्वा जुहुयादाजमन्वहम् सूक्तं पञ्चदशर्च च श्रीकामः सततं जपेत् पद्मानने पद्म उरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्मक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे लभतां देवी सर्वकामाश्च देहि मे पद्मानने पद्मविपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधस्त्वम् पुत्रपौत्रं धनं धान्यं हस्ताश्वादिगवेरथम् प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तु मे वैनतेय सोमं पिबतु वृतः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसिजनिलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् विष्णुपत्नीं क्षमां देवी माधवी माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम् महालक्ष्मीं च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं मह्यते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ शान्ति शान्ति शान्तिः यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽधमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासमा शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भुरि विश्रुवा
ऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतत्वया त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्व द्रविणो न मेधे मेधाम् इन्द्रो ददातु मेधां देवी सरस्वती मेधां मे अश्विनावुभावा धत्तां पुष्करस्रजा अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवीं मेधा सरस्वती सा मां मेधासुरभिर्जुषताहुं स्वाहा आमां मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या ऊर्जस्वती पयसा पिन्वमाना सा मां मेधासु प्रतिकाजुषन्ताम मयि मेधां मयि प्रजां मय्यग्निस्तेजो दधातु मयि मेधां मयि प्रजां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजा मयि सूर्यो भ्राजो दधातु ॐ अथ प्रातः सूक्तम् ॐ प्रातरग्निं प्रातरिन्द्रं हवामहे प्रातर्मित्रा वरुणा प्रातरश्विनाः प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रं हुवेम प्रातर्जितं भगमुग्रं हुवेम वयं पुत्रमदितेर्यो विधर्ता आध्रश्चिदं मन्यमानस्तुरश्चिद्राजाचिदं भगं भक्षित्याः भगप्रणेतर्भगसत्यराधो भगे मां धियमुदवदन्नः भगप्रणो जनय गोभिरश्वैर्भगप्रनृभिर्नृवन्तस्याम् उतेदानीं भगवन्तस्यामोऽत्र पित्व उत मध्ये यह्नाम् उतोदितामघवन् सूर्यस्य वयं देवानां सुमतौ स्याम् भग एवं भगवामस्तु देवास्तेन वयं भगवन्तस्याम् तं त्वा भग सर्व इज्जो हविमीसनो भगपुर एता भवेः समध्वरायोषसो नमन्तदधिक्रावेव शुचये पदाय अर्वाचिनं वसुविदं भगन्नो रथमिवाश्वावाजिम् अवाहन्तु अश्वावतिर्गोमतिर्न उषासो वीरवतिः सदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रपिनायुयं पात स्वस्तिभिः सदा नः यो माग्ने भागिनं सन्तमथा भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु ॐ शान्ति शान्ति शान्तिः अर्गला स्तोत्रम. सर्व देवींना नमस्कार करून
त्यांचे गुणगान करणारे हे स्तोत्र. ह्या स्तोत्राच्या दुसऱ्या ओळींमधून आपल्याला यशधन कीर्ती प्राप्त होऊन शत्रूचा विनाश होतो. हे स्तोत्र दिवसभरामध्ये कधीही ऐकू किंवा म्हणू शकता. अथ अर्गला स्तोत्रम्. ॐ अस्य श्री अर्गला स्तोत्रमन्त्रस्य विष्णु ऋषिः अनुष्टुप् छन्दः श्री महालक्ष्मीर्देवता श्री जगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः. ॐ नमश्चण्डिकायै. मार्कण्डेय उवाच. ॐ जय त्वं देवी चामुण्डे जय भूतापहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तु ते. जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमा धात्री स्वाहा स्वधा नमोऽस्तु ते. मधुकैटभविध्वंसी विधातृ वरदे नमः. रूपं देहि जयं देहि यशो देहि द्विषो जहि. महिषासुरनिर्नाशी भक्तानां सुखदे नमः. रूपं देहि जयं देहि यशो देहि द्विषो जहि. धूम्रनेत्रवधे देवी धर्मकामार्थदायिनी. रूपं देहि जयं देहि यशो देहि द्विषो जहि. रक्तबीजवधे देवी चण्डमुण्डविनाशिनी. रूपं देहि जयं देहि यशो देहि द्विषो जहि. निशुम्भशुम्भनिर्नाशी त्रिलोक्यशुभदे नमः. रूपं देहि जयं देहि यशो देहि द्विषो जहि. वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी. रूपं देहि जयं देहि यशो देहि द्विषो जहि. अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी. रूपं देहि जयं देहि यशो देहि द्विषो जहि. स्तुवब्धो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी. रूपं देहि जयं देहि यशो देहि द्विषो जहि. चण्डिके सततं युद्धे जयन्ती पापनाशिनी. रूपं देहि जयं देहि यशो देहि द्विषो जहि. देहि सौभाग्यमारोग्यं देहि देवी परं सुखं. रूपं देहि जयं देहि यशो देहि द्विषो जहि. विधेहि देवी कल्याणं विधेहि विपुलां श्रियं. रूपं देहि जयं देहि यशो देहि द्विषो जहि. विधेहि द्विषतां नाशं विधेहि बलमुच्चकैः. रूपं देहि जयं देहि यशो देहि द्विषो जहि. सुरासुरशिरोरत्ननिघृष्टचरणेऽम्बिके. रूपं देहि जयं देहि यशो देहि द्विषो जहि. विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तश्च मां कुरु. रूपं देहि जयं देहि यशो देहि द्विषो जहि. देवी प्रचण्डदौर्दण्ड्य दैत्यदर्पनिषूदिनी. रूपं देहि जयं देहि यशो देहि द्विषो जहि. प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे. रूपं देहि जयं देहि यशो देहि द्विषो जहि. चतुर्भुजे चतुर्वक्त्र संसुते परमेश्वरी. रूपं देहि जयं देहि यशो देहि द्विषो जहि. कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके. रूपं देहि जयं देहि यशो देहि द्विषो जहि. हिमाचलसुतानाथ संस्तुते परमेश्वरी. रूपं देहि जयं देहि यशो देहि द्विषो जहि. इन्द्राणीपतिसद्भावपूजिते परमेश्वरी. रूपं देहि जयं देहि यशो देहि द्विषो जहि. देवी भक्तजनोद्दाम दत्तानन्दोदयेऽम्बिके. रूपं देहि जयं देहि यशो देहि द्विषो जहि. भार्यां मनोरमां देहि मनोवृत्तानुसारिणीं.
रूपं देहि जयं देहि यशो देहि द्विषो जहि तारिणी दुर्गसंसारसागरस्याचलोद्भवे रूपं देहि जयं देहि यशो देहि द्विषो जहि इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः सप्तशतीं समाराध्य वरमाप्नोति दुर्लभम् इति श्रीमार्कण्डेयपुराणे अर्गलास्तोत्रं समाप्तम्। सर्वेषां स्वस्तिर्भवतु सर्वेषां स्वस्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां शान्तिर्भवतु सर्वेषां पूर्णं भवतु सर्वेषां
ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे। समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायी स्यात् सार्वभौमः सार्वायुष आन्तादापरार्धात्। पृथिव्यै समुद्रपर्यन्ताय एकराळिति तदप्येष श्लोकोऽभिगितो मरुतः परिवेष्टारो मरुतस्या वसनगृहे आवीक्षितस्य कामप्रेर्विश्वे देवाः सभासद इति। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। अथ नवग्रहस्तोत्र। श्रीगणेशाय नमः। ॐ जपाकुसुमसङ्काशं काश्यपेयं महद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चदसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकार्यं महावीर्यं चन्द्रादित्यविवर्धनं सिंहिकागर्भसम्भूतं तं राहुं प्रणम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणम्यहम्। इति श्रीव्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी
क्षत्रज्जापीडा तस्कराग्निसमुद्भवाः ता सर्वा प्रशमं यान्ति व्यासो भृतेन संशयः। इति श्रीवेदव्यासविरचितम् आदित्यादिनवग्रहस्तोत्रं सम्पूर्णम्।